अथ अष्टाध्यायी प्रथमाध्यायस्य द्वितीयः पादः गाङ्कुटादिभ्यो निङेत् विजयेत् विभाषोर्णोः सार्वधातुकमपित् असंयोगाल्लिट्कित् इन्दिभवतिभ्यां च मृड मृद गुध कुश क्लिशवदवसहत्वा रुद वीद मूष ग्रहि स्वपि प्रत्यः संश्च इको झल् हलन्ताच्च लिंसि चावात्मनेपदेषु उश्च वागमः हनहसिच् यमो गन्धने विभाषोपयमने स्थाध्वोरिच्च नक्त्वा सेट् निष्ठा शीङ् स्वदि मिदि क्ष्विदि थ्रिशः मृषस्तितिक्षायाम् उदुपधाद् भावादिकर्मणोरन्यतरस्यां पूङ्गः त्वाच नोबधात् थपान्ताद्वा वञ्चिलुञ्चरितश्च त्रिषिमृषि कृषेः काश्यपस्य रलो विपदात् थलादेः संश्च ऊकालोज्झ्रस्वदीर्घप्लुतः अचश्च चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः तस्यादित उदात्त मदर्धह्रस्वम् एकश्रुति दूरात् सम्बुद्धौ यज्ञकर्मण्यजपन्यून् खसामसु उच्चैस्तरां वा वषट्कारः विभाषा छन्दसि न सुब्रह्मण्यायां स्वरितस्य तूदात्तः देवब्रह्मणो रनुदात्तः स्वरितात् संहिताया मनुदात्तानाम् उदात्तस्वरितपरस्य सन्नतरः अपृक्त एकाल् प्रत्ययः तत्पुरुषः समानाधिकरणः कर्मधारयः प्रथमानिर्दिष्टं समास उपसर्जनम् एकविभक्ति चापूर्वनिपाते अर्थवद धातुरप्रत्ययः प्रातिपदिकं कृत्तद्धित समासाश्च ह्रस्वो नपुंसके प्रातिपदिकस्य को स्त्रियो रूपसर्जनस्य लुक् तद्धितलुक्कि इद् गोन्याः लुपि युक्तवद् व्यक्तिवचने विशेषणानां चाजातेः तदशिष्यं संज्ञाप्रमाणत्वात् लुब्योगा प्रख्यानात् योगप्रमाणे च तदभावे दर्शनं स्यात् प्रधान प्रत्ययार्थ वचनमर्थस्यान्य प्रमाणत्वात् कालोपसर्जने च तुल्यं जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् अस्मदो द्वयोश्च फल्गुनी प्रोष्ठपदानां च नक्षत्रे छन्दसि पुनर्व स्वोरेकवचनं विशाखयोश्च तिष्य पुनर्व स्वोर्नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यं स्वरूपानामेकशेष एकविभक्तौ वृधो यूना तल्लक्षणश्चे देवविशेषः स्त्री पुंवच्च पुमान् स्त्रिया भ्रातृपुत्रौ स्वस्रि दुहितृभ्यां नपुंसक नपुंसके नैकवच्चास्यान्यतरस्यां पिता मात्रा श्वशुरः श्वश्वा यदादीनि सर्वैर्नित्यं ग्राम्य पशु संघेष्व तरुणेषु स्त्री इति प्रथमाध्यायस्य द्वितीयः पादः।